ଜୟ ମା କାଳୀ। ନମସ୍କାର ଦର୍ଶକ ବନ୍ଧୁ, ମାତୃଶକ୍ତି ଓଡ଼ିଆ ଚ୍ୟାନେଲକୁ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ। ଆଜିର ଭିଡ଼ିଓଟିରେ ଏପରି ଏକ ଚମତ୍କାରୀ ପ୍ରଭୁ ଗଣେଶ ଭଗବାନଙ୍କର ମନ୍ତ୍ର ବିଷୟରେ କହିବି। ଆପଣଙ୍କର ଯାହା ବି ସମସ୍ୟା ଥାଉ ନା କାହିଁକି, ତାହା ଆର୍ଥିକ, ଶାରୀରିକ କିମ୍ବା ମାନସିକ, ସବୁ ସମସ୍ୟାର ସମାଧାନ କରିବାରେ ଏହା ରାମବାଣ ପରି କାମ ଦେବ। ଏହା ସେପରି କାମ ଦେଇଥାଏ କେବଳ ଆପଣଙ୍କର ପ୍ରଭୁ ଗଣେଶ ଭଗବାନଙ୍କ ଉପରେ କେତେ ନିଷ୍ଠା, ଶ୍ରଦ୍ଧା, ବିଶ୍ୱାସ ଅଛି। ଯାହାର ଦୃଢ଼ତା ଯେତେ ହେବ, ତା ରେଜଲ୍ଟ ସେତେ ଶୀଘ୍ର ମିଳିବ। ଯଦି ଆପଣ ଟଙ୍କା, ପଇସା, ଗାଡ଼ି, ବଙ୍ଗଳା ଯାହା ବି ଇଚ୍ଛା କରୁଛନ୍ତି କିମ୍ବା ସଙ୍କଟ ମଧ୍ୟରେ ଫସି ଯାଇଛନ୍ତି, ମୁକୁଳିବାର ବାଟ ଦିଶୁନି, ତେବେ ଆପଣଙ୍କର ଇଚ୍ଛାକୁ ମନ ମଧ୍ୟରେ ମାତ୍ର 5 ଥର କହିଦିଅନ୍ତୁ ଏବଂ ଗଣେଶ ଭଗବାନଙ୍କର ଏହି ଦିବ୍ୟ ମନ୍ତ୍ରକୁ ଧ୍ୟାନର ସହିତ 21 ଥର ଶୁଣିଦିଅନ୍ତୁ। ଏହି ପ୍ରକାର ମନ୍ତ୍ର ଅତି ଶୀଘ୍ର ପ୍ରଭାବ ଦେଖାଇଥାଏ। ମାତ୍ର 10 ସେକେଣ୍ଡରେ ଏହାର ପ୍ରଭାବ ଦେଖିବାକୁ ମିଳିବ। ଯାହା ଆପଣ ଗଣେଶ ଭଗବାନଙ୍କୁ ମାଗିବେ, ମନ୍ତ୍ର ଶେଷ ହେବା ପୂର୍ବରୁ ମଧ୍ୟ ପାଇଯିବେ କିମ୍ବା କିଛି ସମୟ ମଧ୍ୟରେ ମିଳିଯିବ, କିନ୍ତୁ ନିଶ୍ଚୟ ମିଳିବ। ନିଜର ଶ୍ରଦ୍ଧା, ଭକ୍ତି, ଦୃଢ଼ ବିଶ୍ୱାସ କେବେ ହେଲେ ଆପଣଙ୍କୁ ନିରାଶ କରିବ ନାହିଁ। ଆପଣଙ୍କର ଇଚ୍ଛାଠାରୁ ଅଧିକା 4 ଗୁଣ ପାଇବେ। ଏହି ମନ୍ତ୍ରଟିକୁ ଆପଣ ଚାହିଁଲେ 108 ଥର ପାଠ କରିପାରିବେ କିମ୍ବା ଶ୍ରବଣ କରିପାରିବେ, କାରଣ ଆପଣ ଶ୍ରବଣ କଲେ ବା ଜପ କଲେ ସମାନ ଫଳ ପାଇବେ। ତେବେ ଆସନ୍ତୁ ସେ ମନ୍ତ୍ରଟିକୁ ଜପ କରିବା। ଆପଣ ଚାହିଁଲେ ମୋତେ 21 ଥର ଶ୍ରବଣ କରିପାରିବେ। ମନ୍ତ୍ରଟିକୁ ପ୍ରୟୋଗ କରିବା ନିମିତ୍ତ ନିଜର ମଙ୍ଗଳ ପାଇଁ କରିବା ଉଚିତ, ଅନ୍ୟର ହିତ ପାଇଁ କରିବା ଉଚିତ, ମାତ୍ର ଅନ୍ୟର ଅମଙ୍ଗଳ ପାଇଁ ନୁହେଁ। କାରଣ ଏହାର ପ୍ରଭାବ ଯେତିକି ଦେଖାଇବା କଥା, ଯଦି ଅନ୍ୟର ଅମଙ୍ଗଳ ବା କ୍ଷତି ଘଟାଇବାକୁ ଆପଣ ଏହାର ପ୍ରୟୋଗ କରନ୍ତି, ତେବେ ଆପଣ ବହୁତ ଅସୁବିଧାରେ ପଡ଼ିବେ। ତେଣୁ ଏ ମନ୍ତ୍ର ପ୍ରୟୋଗ କରିବା ନିମିତ୍ତ ଅତି ସାବଧାନ ସହକାରେ କରିବାକୁ ପଡ଼ିବ। ଚାଲନ୍ତୁ ଜାଣିବା ସେ ଗଣେଶ ପ୍ରଭୁ ଭଗବାନଙ୍କର ଦିବ୍ୟ ମନ୍ତ୍ରଟିକୁ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନಂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତಂ। ମମ ବେଦାନ୍ତ ବେଗମସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣାୟ ଶ୍ରୀ ଗଣେଶାୟ। धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम। ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନಂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନಂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ ଶୈଳ ଜାଗ୍ରତ ଏକଦନ୍ତାୟ ସତ୍ୟପୂର୍ଣ୍ଣ ଶ୍ରୀ ଗଣେଶାୟ ଧନଂ ପ୍ରଦାୟ ଚ ମାମୃତମ୍। ମମ ବେଦାନ୍ତ ବିଘଂସାନନ୍ଦ ବାସିନେ। शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं। मम वेदान्तविगमसानन्दवासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री। वरदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम वेदान्तविगमसानन्द वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्रीगणेशाय धनं प्रदाय च मामृतं मम। वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने शैलजाग्रत एकदन्ताय सत्यपूर्णाय श्री गणेशाय धनं प्रदाय च मामृतं। मम वेदांत विगमसानंद वासिने।